गिरिराज हिमाचलकृत शिवस्तोत्रम् हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः त्वम् ईश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतिः प्रकृतिश्च प्राकृतः प्रकृते परः नानारूपविधाता त्वं भक्तानां ध्यानहेतवे येषु रूपेषु यत्प्रति तत्तद्रूपं बिभर्षि च सूर्यः त्वं सृष्टिजनकः आधारः सर्वतेजसां सोमस्त्वं शस्यपाता च सततं शीतरश्मिनां वायुस्त्वं वरुणस्त्वं च त्वम् अग्निः सर्वदाहकः इन्द्रः त्वं देवराजश्च कालो मृत्युः यमः तथा मृत्युञ्जयो मृत्युः कालकालो यमान्तकः वेदः त्वं वेदकर्ता च वेदाङ्गपारगः विदुषां जनकस्त्वं च विद्वांसस्य विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः वाक् त्वं वाकाधिदेवी त्वं तत्कर्ता तद्गुरुः स्वयम् अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः इत्येवम् उक्त्वा शैलेन्द्रः ततस्थो धृत्वा पदाम्बुजं तत्रोवास तमाबोध्य चावरुह्य वृषा शिवः स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे अपुत्रो लभते पुत्रं मासम् एकं पठेत् यदि भार्याहीनो लभेत भार्यां सुशीलां सुमनोहरां चिरकालगतं वस्तु लभते सहसा ध्रुवं राज्यभ्रष्टो लभेत राज्यं शङ्करस्य प्रसादतः कारागारे श्मशाने च शत्रुग्रस्ते अतिसङ्कटे गम्भीरे अतिजलाकीर्णे भग्नपोते विषादने रणमध्ये महाभीते हिंस्यजन्तुसमन्विते सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः इति श्रीब्रह्मवैवर्तपुराणे हिमालयकृतं शिवस्तोत्रं सम्पूर्णम्। ॐ नमः शिवाय।